हरये नमः। गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन् नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। दशकं 28 महालक्ष्मी अवतारं। करलं तरलानलं पुरस्तात् जलतेरुद्विजकालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निबभौ भवत्प्रियार्थं। विमदस्सुसुरासुरेषु जाता सुरभिस्तां ऋषिशून्यदाश्रितात्मन् हृदामन् हयरत्नमभूतते परत्नं द्युतरुषाप्सरसस्सुरेषु தானி. மூணாவது ஸ்லோகம் மகாலட்சுமி அவதார ஸ்லோகம். ஜகதீஷ பவத்பரா ததானி கமனீயா கமலா பபூவ தேவி அமலாமவலோக்யயாம் விலோலக சகலோபி ஸ்பிருகயாம் பபூவ லோகः. மூணாவது ஸ்லோகத்துக்கு அப்புறம் மகாலட்சுமி அஷ்டகம் சொல்லணும். त्वयि दत्तहृदे तथैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यधारी सकलोपहृताभिशेषणीयैः ऋषयस्तां श्रुतिकीर्भिरभ्यषिञ्चन् अभिषेकजलानुपाधिमुक्त त्वदपाङ्कैरविभूषिताङ्गवल्ली मणिकुण्डलपीतचेलहार प्रमुखैस्ताममरादयोन्वभूषन् वरणस्रजमातभृङ्खनादां ततती सा कुचकुम्भमन्तयाना पतसिञ्चितमञ्चुनूभुरा त्वां कलितव्रीलविलासमाससाद गिरिशस्दृहिणादि सर्वदेवान् गुणभाजोऽभ्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता द्वय्यनयाभिदिव्यमाला उरसादरसा ममानिधैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्ष्णश्री परिवृष्ट्या परिपुष्टमास विश्वं द्वदुरो विलसत्तदीक्ष्णश्री परिवृष्ट्या परिपुष्टमास विश्वम् अधिमोहनविभ्रमातधानी मदयन्ती खलु वारुणी निरागा तमसक्पदवीमतास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः दरुणाम्बुदसुन्दरस्तथा त्वं ननु धन्वन्त्रिरुद्धितो पुराशेः अमृतं कलशे वहन्कराभ्याम् அகிலார்த்திம் ஹரமாருதாலயேஷ. இந்த ஸ்லோகம் தன்வந்திரி அவதாரம் பண்ணுற ஸ்லோகம். பாயசம் நிவேத்தியம் பண்ணணும். ஹரையே நமஹ. குருவாயூரப்பா சரணம். சர்வத்திர கோவிந்த நாம சங்கீர்த்தனம் கோவிந்தா கோவிந்தா.